नमस्ते वार्ता संस्कृतं प्रति स्वागतं एमत्र विजयश्री आदौ प्रमुख वार्ताः मुट्टिल वृक्षचोरणे प्रतिरोधं आचरित्वा राज्यसर्वकारः दोषमाचरिताः अधिकारीणाम् उपरि प्रक्रमः स्वीकरिष्यति इति राजस्व विभाग मंत्री गूढयत्ने अधिकारिणः च अन्तर्भूता इति विचारणसंघः सञ्चाररोधस्य निरसनेन सामाजिकाः जीवनं प्रति वणिजकेन्द्राणाम् उद्घाटनं समभवन् मधुशालानाम् उद्घाटनमपि प्रवृत्तम् यात्रासेवा पुनरारब्धा सामाजिकयानानि वार्ताः विस्तरेण हरियाणा राज्ये वृक्षेभ्यः सेवननिवृत्तिवेतनं प्रकल्पयित्वा सर्वकारः पञ्चसप्ततिधिकम् आयुः विद्यमानवृक्षेभ्यः प्रतिवर्षं पञ्चशताधिकद्विसहस्रं रूप्यकाणि प्रदास्यन्ति वृक्षभूमेः अधीशेभ्यः धनमिदं प्रदास्यन्ति प्राणवायुदेवतासेवननिवृत्तिवेतनपरियोजनायाः उद्घाटनं मुख्यमंत्री मनोहरलाल खट्टर् प्रख्यापयत् सर्वेषु गृहेषु पानजलप्रापणाय केन्द्रसर्वकारेण जलजीवन परियोजना सुदृढं करिष्यति परियोजनार्थं केरलराज्याय वर्षेस्मिन् नवपञ्चाशतोत्तर चतुश्शताधिक अशीतिसहस्र एकलक्षकोटिरूप्यकाणि प्रदास्यन्ति चतुर्विंशत्युत्तर द्विसहस्रतमे वर्षे सर्वेषु गृहेषु पानजलप्रापणमेव केन्द्रसर्वकारस्य लक्ष्यम् सर्वेषु गृहेषु अपि पानजलसुविधां प्रदातुं केन्द्रसर्वकारेण आविष्कृत जलजीवन पद्धतिः नवोन्मेषम् आर्जयति अयं पद्धतिद्वारा वर्षेऽस्मिन् केरलाय एकसहस्राधिकं कोटिरूप्यकाणाम् अनुज्ञा प्राप्ता गत आर्थिकवर्षे केरलाय चतुरधिक चतुर्शतं कोटिरूप्यकाणाम् अनुज्ञा प्राप्तामासीत् चतुर्विंशत्युत्तर द्विसहस्रतम वर्षे सर्वेषु गृहेषु अपि पानजलसुविधा प्रदातुमस्ति पद्धतेः लक्ष्यः जलजीवन पद्धतेः प्रारम्भणवेलायां केरले सप्तनवतिलक्षं गृहेषु षोडशदशांशं गृहेषु अपि पानजलसुविधा न आसन् प्रतिमासं जलजीवन पद्धतेः अवलोकनं करणीयमिति केन्द्रजलविभागमन्त्री निर्देशमदात् जल जीवन मिशन वार्तादलं जनम् केरलराज्ये सञ्चाररोधे अवमोघः ख्यापितः अनेन जनजीवनं साधारणतां प्रति गमिष्यति आपणानि उद्घाटितानि जनसङ्कुलानि न्यूनीकरणाय रक्षीपुरुषाणां सेवनम् अनुवर्तते अनुसङ्क्रमण अर्हमनु चत्वारि विभागमिति प्रकारे विभज्य आसन् सञ्चाररोध अवमोघः टेस्ट पॉजिटिविटी अर्हः ऊन अष्ट इति अंकित प्रदेशानाम् उद्घाटनं समभवन् एतेषु स्थानेषु प्रातः सप्तवादनात् रात्रि सप्तवादनपर्यन्तम् आपणेभ्यः अनुज्ञा विद्यन्ते परन्तु स्थानेऽस्मिन् सर्वकार अर्धसर्वकारस्थानेषु पञ्चविंशति प्रतिशतं कर्मकरेभ्यः भवन्ति अनुज्ञा टेस्ट पॉजिटिविटी अर्हः अष्टात् अधिकं विद्यमानस्थानेषु सुशक्तनियन्त्रणैः आपणोद्घाटनं कर्तुमस्ति अनुज्ञा टेस्ट पॉजिटिविटी अर्हः विंशति प्रतिशतात् अधिकमस्ति तर्हि सञ्चाररोधः भविष्यति एवं च त्रिंशत् प्रतिशतात् अधिकं चेत् सुशक्त सञ्चाररोधप्रक्रमः प्रकल्पयिष्यति नियन्त्रणेषु अवमोघाः विद्यमानस्थानेषु KSRTC यात्रासेवा आरब्धा भागिकनियन्त्रणानि प्रकल्पितकेन्द्रेषु यात्रां कर्तुं सत्यप्रस्तावस्य अनिवार्यता अस्ति एतेषु स्थानेषु परीक्षा अन्त्यक्रियाधिकार्येषु अनुज्ञा प्रदास्यन्ति समयेऽस्मिन् अवश्यमस्ति चेत् जनपदाधिकारिभ्यः अधिकनियन्त्रणं प्रकल्पितुम् अनुज्ञा विद्यन्ते वार्तादलं जनम् कोरोना प्रतिरक्षण सूच्यौषध लभ्यता तत्समये परिजानीतुं न शक्यते इत्यतः सूच्यौषध प्रापणस्य मुख्य प्रतिसन्धिः समस्या परिहारार्थं कोच्चि पनङ्गाड् अभिज्ञयः छात्रेण आविष्कृत सूच्यौषध फैण्डर् लघुतन्त्रांशेन ज्ञातुं शक्यते अनुज्ञा प्राप्ता चेत् प्ले स्टोर् मध्ये प्राप्स्यते केरल कर्णाटक तट प्रदेशेषु तथा लक्षद्वीप प्रदेशे अपि सुशक्त वायु प्रवाह साध्यता वर्तते अतः धीवराः समुद्रं प्रति न गमनीयम् इति केन्द्र वातावरण गवेषण केन्द्रेण असूचयत श्वः पर्यन्तं नियन्त्रणं भविष्यति चत्वारिंशत्तः पञ्चाशत् किलोमीटर् वेगेन वायुप्रवाह साध्यता च वर्तते
वार्ता संस्कृतम् अत्र संबद्धते अग्रिमवार्ता संस्कृतम् श्वः सायं पञ्चवादने अधिकवार्तानां दृश्यानां कृते जनम् टीवी.com सन्दृश्यतां शुभं भूयात्।